सरस्वत्यभ्यां सरस्वती सरस्वत्यभिनो नोभि सरस्वती सरस्वत्यभिनाः अभिनो नोभ्याभिनो नेषि नेषि नोभ्याभिनो नेषि नो नेषि नेषि नो नो नेषि वस्यो वस्यो नेषि नो नो नेषि वस्याः नेषि वस्यो वस्यो नेषि नेषि वस्यो मा वस्यो नेषि नेषि वस्यो मा वस्यो मा पाप मा वस्यो मा पाप मा पस्फरी स्फरीरप मा पस्फरीः अपस्फरीः स्फरीरपापस्फरीः पयसा पयसा स्फरीरपापस्फरीः पयसा स्फरीः पयसा पयसा स्फरीः स्फरीः पयसा मा पयसा स्फरीः स्फरीः पयसा मा पयसा पयसा मा नो मा पयसा मा नाः मानो न मानो नो मा न आधग धगा नो मा न आधग न आधग धगानो न आधग आधग धगिति घट जुषस्व नो जुषस्व न सख्या सख्या नो जुषस्व न सख्या सख्या नो न सख्या वेश्या वेश्या सख्या नो न सख्या वेश्या सख्या वेश्या वेश्या सख्या वेश्या च वेश्या सख्या वेश्या च वेश्या च वेश्या वेश्या च मा च वेश्या वेश्या च मा च मात्मत्वन्मा च मात्मद मात्मत्वन्मा मात्मत्क्षेत्राणि क्षेत्राणि त्वन्मा मात्मत्क्षेत्राणि त्वत्क्षेत्राणि क्षेत्राणि त्वत्क्षेत्राण्यरणान्यरणानि क्षेत्राणि त्वत्क्षेत्राण्यरणानि क्षेत्राण्यरणान्यरणानि क्षेत्राणि क्षेत्राण्यरणानि गन्मगन्मारणानि क्षेत्राणि क्षेत्राण्यरणानि गन्मा हरणानि गन्मगन्मारणान्यरणानि गन्मा गन्मेति गन्मा श्रीर्वर्चस्वमायुष्यमारोग्यमाविधात् शोभमानं महीयते धान्यं धनं वशं बहुकीर्तिलाभं शतसंवत्सरम्